कर्मणि अस्मिन् अनाश्वास्ये धूम्रात्मनां भवान् आपायेति गोविंद पाद पद्मासवं मधु। कर्मणि अस्मिन् अनाश्वास्ये धूम्रात्मनां भवान् आपायेति गोविंद पाद पद्मासवं मधु। इदानीं ऋषयः सूतं प्रति आशीर्वादं प्रत्यर्पयन्। कुतः? इदानीं कारणान्तरम् उच्यते। यतः अस्मिन् कर्मणि कर्मण्यस्मिन् अर्थात् अस्मिन् सत्रे अनाश्वास्ये अर्थात् कोऽपि अत्र अस्मिन् सत्रे विश्वासं नैव करोति। एतादृश अनाश्वास्ये अविश्वसनीये अस्मिन् कर्मणि अर्थात् वैगुण्य बाहुल्येन निश्चयरूपेण फलं भवति इति नास्ति। सर्वत्रापि यागेषु वैगुण्यं भवति। यजमानस्य पुरोहितस्य द्रव्याणाम् स्थलस्य कालस्य एवं रूपेण बहुवैगुण्यं भवति। एवञ्च यद्यद् अस्माभिराचर्यते तत्सर्वं फलं प्रददाति इति नैव निश्चितम्। एवञ्च अस्मिन् सत्रे अनाश्वास्ये अस्मिन् सत्रे अविश्वसनीये अस्मिन् सत्रे वैगुण्यबाहुल्येन फलनिश्चय अभावात् यः कोऽपि अत्र विश्वासं न करोति। एतस्मिन् सत्रे धूमधूम्रात्मनां धूमेन धूम्रात्मनां धूमेन धूम्रः वर्णः अर्थात् आत्मा देहः अस्मिन् यज्ञे आहुतिप्रदानेन सर्वत्रापि धूमः प्रसारितो वर्तते। अनेन धूमेन सर्वेषां देहाः धूम्रवर्णः सञ्जातः। अतः धूम्रवर्णात्मनाम् इति उक्तम्। आत्मा इत्यस्य अत्र देहः इत्यर्थः। धूमेन धूम्रवर्णः अर्थ आत्मा देहः येषान्ते वयं सर्वे धूमधूम्रात्मानः तेषामस्माकम् अर्थात् बहुकालपर्यन्तम् अस्मिन्नैव सत्रे अत्रैव उपवेशेन अस्माकं देहः पूर्णरूपेण धूम्रवर्णात्मतां गतः। एते वयं धूम्रात्मनां भवान् किं करोति इदानीम् इति चेत् तान् आसवम् इत्यस्य मकरन्दम् इत्यर्थः। मधु आसवं मधुरं गोविन्दपादपद्मासवं गोविन्दस्य श्रीकृष्णस्य पादौ एव पद्मे तादृश पद्मविषयक आसवं मकरन्दं भवान् आपाययति अस्माकं पातुं प्रयच्छति भवान्। निरन्तरम् उपन्यासद्वारेण प्रयच्छति भवान् अस्माकं धूम्रात्मनां भवान् आपायेति गोविंद पाद पद्मासवं मधु इति अतएव उक्तम् अत्र। एवञ्च एतादृशं महत्कर्म त्वया कृतमस्ति। अतः भवतां कृते अस्माभिः आशीर्वादः प्रदेयः। कृतज्ञाः वयं। यतः निरन्तरं श्रीकृष्णस्य
पादपद्मम् आश्रित्य तच्चरितं भवान् कथयति, वयं शृणुमः। भवान् पाययति अस्मान्, कथां पाययति भवान् अस्माकं प्रति, अतः अस्माभिः पूर्णरूपेण आशीर्वादः दीयते इति उक्तवन्तः। कर्मण्यस्मिन्ननाश्वास्ये धूमधूम्रात्मनां भवान् आपायेति गोविन्दपादपद्मासवं मधु। अनन्तरं आचार्य, आसवम् इत्युक्ते अमृतम्। आसवं नाम मकरन्दं। मकरन्दम्। पुष्पेषु उपलभ्यते किल, पुष्पेषु मकरन्दः भवति किल। आसवम् इत्यस्य अन्यान्य अर्थाः सन्ति। आसवम् इति मद्यं प्रत्यपि उच्यते। अतः अत्र अस्माकं गोविन्दपादपद्मासवम् इति उक्तम्। अतः अत्र आसवं नाम मकरन्दम् इत्यर्थः। तदेव उच्यते एतत् कुतः, अत्र किं भवति। यद्यपि यज्ञः प्रवर्तते, सत्रं प्रवर्तते, अस्मिन् सत्रे भगवान् भगवत्कथां भवान् कथयति, वयं पिबामः, एवं किल। एवञ्च ज्ञानमेव उपलभ्यते, सत्रस्य आवश्यकता कुतः, सत्रं कुतः। साक्षादेव केवलं श्रीमद्भागवतकथामृतस्य पानं भवतु, सत्रस्य आयोजनं कुतः इति चेत् तदुच्यते कर्मणा ज्ञानमातनोति इति श्रुतिः वर्तते। एवञ्च श्रुतिः एवं वदति। एवञ्च एतादृशयागकरणेन, यज्ञस्य अनुष्ठानेन अस्माकम् अन्तःकरणं शुद्धं भवति। शुद्धे अन्तःकरणे ज्ञानं प्रकाशते। अतः हरिज्ञानलब्धये यागपरम्पराभिः अस्माभिः एतत् सर्वं यागपरम्परां वयं कुर्मः। परन्तु अत्र अनाश्वास्ये अतः परन्तु अत्र सर्वेषां सत्रे आश्वासः नास्ति। एवञ्च यज्ञाचरणेन अस्माकं यदि अन्तःकरणं शुद्धं भवति, तर्हि हरिकथायाः श्रवणं कुतः। एकेन एव अलम्, यज्ञस्य आचरणं, तस्मिन् सत्रे एव श्रीमद्भागवतस्य श्रवणञ्च इति उभयमपि कुतः इति चेत् अनाश्वास्ये सत्रस्य यागफलदत्वं सत्रस्य न निश्चितम्। अतः तदेव उच्यते अनाश्वास्ये इति, तदेव उक्तम्। पूर्वं तदेव उक्तं किल। कर्मणि, अस्मिन् अनाश्वास्ये कर्मणि इति अतः एव उक्तम्। अत्र यज्ञाचरणप्रसङ्गे वैगुण्यबाहुल्यं भवति। एवञ्च अनेन आचरणेन, यज्ञस्य आचरणेन अस्माकम् अन्तःकरणं कर्मणा ज्ञानमातनोति इति वर्तते। कर्म यदि शुद्धं भवति तर्हि एव ज्ञानमातनोति। कर्म शुद्धं भवति वा न वा, आश्वासः नास्ति, विस्रम्भः नास्ति। अतः अनाश्वास्ये अस्मिन् कर्मणि धूमधूम्रात्मनां भवान्, एतत् समीचीनं वर्तते। वेदव्यासैः कथम् उच्यते, त्रिविक्रम अत्र पश्यतु।
धूमधूम्रात्मनां भवान् इति लिखितम्। एतत् कुतो वक्तव्यं भोः? सर्वत्र धूमः प्रसरति, अस्माकं देहोऽपि धूम्रवर्णयुक्तो भवति, अर्थात् नीलवर्णयुक्तो भवति। कुतः? एतस्मिन् धूमे एव वयं स्मः। इदानीं सर्वत्रापि धूमः आवृतो वर्तते, तत्रैव सर्वे ऋषयः सन्ति, अतः धूमावृताः सर्वे धूम्रवर्णयुक्ताः वर्तन्ते इति लिखितं। तदेव उच्यते एतत् सत्यं। किं सत्यं? धूमेन अस्माकं देहाः धूम्रवर्णयुक्ताः अभूवन्, एतत् सत्यं। परन्तु अयं धूमः, पवित्रीकृतः अयं धूमः अस्माकम् अन्तःकरणं शुद्धं करोति वा न वा? एतत् न जानीमः वयम्। बाह्ये अशुद्धिर्भवति, धूमेन धूम्रवर्णयुक्ताः वयं, तत् समीचीनं। बहिर्भागे देहे पुनः कालुष्यं भवति, धूम्रवर्णः भवति। यद्यपि श्वेतवर्णयुक्ताः सर्वे ऋषयः धूमस्य संस्पर्शेन किमभूत्? धूमवर्णयुक्ताः आसन्। एवञ्च कथम् उच्यते इति चेत् बाह्ये कालुष्यं वर्तते, अन्तःकरण, अतः आत्मनामिति प्रयोगः कृतः। आत्मशब्दस्य मनः इत्यपि अर्थो वर्तते, देहः इत्यपि अर्थो वर्तते। देहः पुनः धूम्रवर्णयुक्तः, समीचीनम्। आत्मा पुनः कथमस्ति इदानीम्? अनेन धूम्रवर्णस्य आच्छादनेन अस्माकं पुण्यम् उपलभ्य अस्माकं मनांसि किं शुद्धानि सञ्जातानि वा? एतत् न ज्ञातम्, एतत् न ज्ञातम्। कुतः? अनाश्वास्य अस्मिन् कर्मणि इति उक्तम्। आश्वासो नास्ति, अन्तःकरणं शुद्धं करोति इति आश्वासो नास्ति, परन्तु बहिः किं सम्पन्नम्? अशुद्धं सम्पन्नम्। धूम्रात्मानः वयं, धूम्रवर्णात्मानः। एवं किल? बाह्ये पुनः सर्वत्रापि धूमस्य आवरणेन देहे यत्र कुत्रापि यदि एवं स्पर्शनं कुर्मः, हस्तं प्रति नीलवर्णः आगच्छति। कुतः? धूम्रेण आच्छादिताः वयं, धूमेन आच्छादिताः। एवञ्च बाह्ये अशुद्धिः वर्तते, आन्तरे शुद्धिः अनेन कर्मणा भवति वा न वा न ज्ञायते। यद्यपि भवेत्, तदर्थमेव यज्ञादिकम् आचर्यते अस्माभिः। अन्तःकरणशुद्ध्यर्थम् उपवासः क्रियते। श्वः एकादशी, एवं किल? उपवासः क्रियते। उपवासः किमर्थं क्रियते? अन्तःकरणशुद्ध्यर्थम्। तद्वदेव सत्रम् आचरितम् अत्र ऋषिभिः। कुतः? अन्तःकरणशुद्ध्यर्थम्। अन्तःकरणम्, आन्तरिकम् अन्तःकरणं शुद्धं वा अशुद्धं वा जातं न ज्ञायते इति तैरेव उक्तम्, अनाश्वास्ये अस्मिन् सत्रे इति। परन्तु बाह्ये पुनः कालुष्यं सञ्जातम्। द्रष्टॄणां पुरुषाणां पुनः अत्र महान् यज्ञः प्रवर्तते इति ज्ञायते। सर्वत्रापि धूमः प्रसृतो वर्तते। आन्तरिकरूपेण शुद्धिः सञ्जाता वा न वा को वा जानाति? यतः अनाश्वास्ये अस्मिन् कर्मणि इति उक्तम्। अत्यन्तं समीचीनतया उक्तम्। आचार्य धूमधूम्रात्मनां भवान्। अतः किं करोति? अतः अत्र ऋषिभिः उच्यते अतः यज्ञाचरणेन अस्माकम् अन्तःकरणं शुद्धं भवति वा न वा न ज्ञायते। देहः धूम्रवर्णयुक्तः अशुद्धः सञ्जातः, देहः। मनः शुद्धं सम्पन्नं वा न ज्ञायते। अतः श्रीमद्भागवतकथामृतं शृणुमः वयं। तेन अस्माकं मनः पूर्णरूपेण शुद्धं भवति।
तदर्थं भवान् किं कृतवान् अत्र आगत्य अस्माकं श्रीमद्भागवतकथामृतं पाययति इति उक्तम्। एवञ्च श्रीमद्भागवतकथामृतस्य यज्ञादपि आधिक्यं वर्तते। बहु आयासेन यज्ञादिकं यत् समाचर्यते ततोपि यदि श्रीमद्भागवतकथामृतं श्रूयते तर्हि अंतःकरणं शुद्धं भवति। अंतःकरणे भक्तिः उदेति, भक्तिः जागर्ति। तदेव उच्यते। कर्मण्यस्मिन्नाश्वासे धूमधूमरात्मनां भवान् आपायेति गोविंद पाद पद्मासवं मधु इति उक्तम्। आचार्य हाँ। किञ्चित् तत्र इत्युक्ते शास्त्रैः एतत् विहितं वा यत् याज्ञस्य यः धूम्रः No, low system भवति resources may affect your audio quality. Try closing some applications to improve performance. इति वर्तते अत्र। न श्रूयते? आचार्य श्रूयते वा? आडियो समीचीनतया न श्रूयते। इदानीम् इदानीं श्रूयते? हरि ओम्। हरि ओम्। नैव नैव न? श्रूयते। अस्तु अस्तु अलं तर्हि भवान् वदतु। नैव श्रूयते भोः। पद्मावती वदतु किञ्चित्। हरये नमः। अस्याः ध्वनिः श्रूयते। No, there are more विक्रमः applications. किं पृष्टवान्? मम प्रश्नः आसीत् यत् इदानीं श्रूयते। इदानीं श्रूयते। मम तत्र संशयः यः इति वर्तते यत् शास्त्रैः तत् वास्तुतः विहितं यत् याज्ञस्य धूम्रः यः उत्पद्यते सः अस्मान् तत्र पुटीकरोति, शुद्धीकरोति इति वा सत्यम्? आचार्य हरि ओम्। एवं तत्र अत्र श्लोके किं लिखितं वर्तते? धूम धूम धूम्रात्मनाम् इत्येव, अशुद्धम् इति न लिखितं। परन्तु धूमेन शरीराणि पुनः धूमेन देहाः अत्र पुनः धूम्रवर्णयुक्ताः सञ्जाताः, तावदेव लिखितम्। एवञ्च तदेव एवञ्च धूमेन धूम्रतया अर्थात् धूम्रवर्णयुक्तत्वात् देहानां पवित्रीकृतशरीरान् अस्मान् इत्येव अर्थः। अतः वयं पवित्रताङ्गताः, पावित्र्यम् अस्माकं सञ्जातम्। पावित्र्यम् अस्माकं कुतः सञ्जातम्? सत्रे वयं भागं गृहीतवन्तः, सत्रं कृतवन्तः। अतः अत्र धूमः समागतः, धूमेन धूम्रवर्णाः वयं सञ्जाताः। अतः धूमस्य होमधूमस्य संस्पर्शनेन अस्माकं पावित्र्यं सञ्जातम्। अतः अस्माकं पवित्रीकृत शरीरान् अस्मान् मधुरं गोविन्दपद्मासनं पादपद्मासवम् आपायेति, अर्थात् पादपद्मात् आसूयत इति आसवम्, पादपद्मात् आसूयत इति आसवम् अर्थात् मधु मधु आसवम् इति अत्र लिखितं। मधुरम् आसवम् मकरन्दम् अनेन सत्रयागः सफलो जातः इत्यर्थः।
किन्तु कुत्रचित् शास्त्रेषु तदेव तत्र उक्तं यत् धूम्रस्य यज्ञस्य धूम्रः अस्मान् पवित्रीकुर्यात्। एवं तदेव अतः एवं धूमः एवं अस्माकं पवित्रं करोति परन्तु बाह्ये शरीरे पावित्र्यं न भवति शरीरे पुनः धूमवर्णः भवति किल हा इदानीं यदि स्पर्शनं करोति एवं कुर्मः तर्हि हस्तं प्रति किम् आगच्छति नीलवर्णः आगच्छति एतत्तु समीचीनम् एतद् भवत्येव अत्र किमुच्यते अत्र एतेषाम् अभिप्रायः कः अर्थात् धूमस्य संस्पर्शनेन अस्माकं बाह्यदेहः शुद्धतां गतः अतः भवान् यदि शुद्धात्मनां शुद्धदेहानाम् अस्माकं प्रति भवान् भागवतं वक्तुं शक्नोति शरीरे यदि शुद्धिः न भवति तर्हि कथं भागवतं श्रोतुं वयं प्रभवामः अतः धूमस्य संस्पर्शनेन अस्माकं देहाः इदानीं शुद्धतां गताः अतः भवान् किं करोति भागवतं पाययति इति उक्तम् समीचीनमेव इत्युक्ते आम् हा? आम् इत्युक्ते समीचीनमेव धूम्रः केवलं बाह्यशरीरं हा शुद्धं करोति। बाह्यशरीरस्य शुद्धिं करोति परन्तु अत्र अयं शब्दः वर्तते किल किं शब्दः वर्तते अनाश्वास्ये अस्मिन् कर्मणि इति कुतः उक्तम् यतः इदानीं यत् सत्रम् आचरितं तेन सत्रेण तत् सत्रे तस्मिन् सत्रे यः धूमः समागतः तेन धूमेन वयं धूम्रवर्णयुक्ताः अभूवन् एवञ्च अस्माकं बाह्यशुद्धिः समुत्पन्नः इत्येव यदि अभिप्रायः तर्हि अनाश्वास्ये अस्मिन् सत्रे इति वक्तव्यं कुतः सर्वेषाम् आश्वासः वर्तते शुद्धतां वयं गच्छामः इति तदेव उच्यते अनाश्वास्ये अस्मिन् अतः अनाश्वास्ये इति वर्तते किल श्वः अतः अनाश्वास्ये अस्मिन् कर्मणि इति वर्तते किल अतः अनाश्वास्ये इति शब्दस्य अन्यः अर्थोऽपि वर्तते ज्ञातं वा अनाश्वास्ये इत्यस्य कः अर्थः अविश्वसनीये इति आपाततः अयमर्थः प्रतिभासते परन्तु श्वः इति वर्तते श्वः नाम श्वः अद्य श्वः एवं किल तत्र श्वः समोक्ष अनवसरे श्वास्ये इति न अनाश्वास्ये इत्यस्य अर्थः कः श्वः तत्र इदानीम् अत्र पश्यतु शब्दस्य स्वारस्यम् अनाश्वास्ये इति वर्तते श्वासः ज्ञातं किल श्वास्ये श्वासप्रसङ्गे इत्यर्थः
अनाश्वास्ये इत्यस्य अर्थः कः? अनाश्वास्ये इत्यस्य श्वासमोक्ष अनवसरे श्वासस्य विमोचनार्थमपि अस्माकम् अत्र अवकाशो नास्ति। तथा वयं वेदवचनानि ब्रूमः, श्वासस्य मोक्षणार्थमपि अस्माकम् अवकाशो नास्ति। तथा वयं वेदपठनं कुर्मः। अग्निमे ईळे पुरोहितं यज्ञस्य देवमृत्युजम् एवं क्रमेण स्वाहा पुनः एवञ्च श्वासस्य मोक्षणार्थमपि अस्मिन् सत्रे कर्मणि अस्माकम् अवकाशो नास्ति इत्यर्थः। श्वास्ये अनाश्वास्ये श्वासमोक्ष अनवसरे श्वासस्य मोक्षणार्थमपि अत्र अवकाशो नास्ति। तथा अस्माभिः पूर्णमनसा वेदानां वचनानां पठनेन सत्रं कृतवन्तः। अतः अनाश्वास्ये अस्मिन् सत्रे इत्यस्य अयमर्थः। आचार्य श्वास नाम अविश्वसनीये किम्? अस्मिन् सत्रे इति नार्थः। अविश्वसनीये सत्रे इति एकः अर्थः उक्तः। अन्यः अर्थः कः? श्वासमपि त्यक्तुम् अत्र अवकाशो नास्ति। तथा वयं वेदादिकं पठामः, भगवच्चिन्तनं कुर्मः, तादृशसत्रमिदं पुण्यकरम्। अतः आचार्य अनाश्वास्ये आचार्य इदानीम् अत्र श्वास नाम किम्? श्वासः उच्छ्वासः निश्वासः इति वर्तते किल। श्वासो नाम मुखात् वायोः निस्सरणं। श्वासः Breathe. ब्रीथिंग ब्रीथ ब्रीथ श्वास्ये अस्मिन् सत्रे श्वास्ये नाम श्वास मोक्षण अवसरे। परन्तु अस्मिन् सत्रे अस्माकं श्वासस्य मोक्षणार्थमपि श्वासस्य निस्सरणार्थमपि अस्माकम् अवकाशो नास्ति। अतः अनाश्वास्ये तथा वयं सत्रं कृतवन्तः। अत्यन्तं पुण्यकरम् इदं सत्रम्। अत्र धूमः समुत्पन्नः। तेन धूमेन वयम् अस्माकं देहाः धूम्रवर्णयुक्ताः सञ्जाताः। अतः अत्यन्तं शुद्धतां बाह्यरूपेण गताः वयम्। अतः आन्तरेण शुद्धिम् आदातुम् अयं भगवान् सौम्यः सूतः अस्माकं श्रीमद्भागवतं पाययति इत्यर्थः। ज्ञातं वा? हरये नमः। अथवा अनाश्वास्ये इत्यस्य अन्यः अर्थः अपि वक्तुं शक्यते। अनाश्वास्ये इत्यस्य अन्यः अर्थः कः? अन्यप्रसंग अवसर विदुरे इत्यर्थः। अनाश्वास्ये इत्यस्य आश्वास्यम् अनाश्वास्यम् आश्वासनयोग्यम् आश्वासनयोग्यः अन्यप्रसंगः नास्ति अत्र। अतः अनाश्वास्ये अन्यप्रसंगरहिते अन्यप्रसंग अवसर रहिते अस्मिन् सत्रे अन्यप्रसंगः नास्ति। अर्थात् केवलं भगवतः कथा अत्र श्रूयते। परस्परं सम्भाषणादिकं वा सांसारिक विचारं वा अत्र न परस्परं कुर्मः। ज्ञातं वा कः अर्थः इति? अनाश्वास्ये इत्यस्य अर्थः कः? आश्वास योग्यम् आश्वास्यम् अर्थात आश्वासनम्
अर्थात् अन्यप्रसङ्गस्य आलापनं तादृश अन्यप्रसङ्ग आलापनरहिते अनाश्वास्ये अर्थात् अत्र ये सत्रे भागं गृहीतवन्तः ऋषयः ते सर्वे सांसारिकवार्तां नैव कुर्वन्ति, केवलं भगवच्चिन्तनं कुर्वन्ति। अत एव तेषां प्रति हरिकथायाः श्रवणम् अत्र क्रियते इत्यर्थः। अतः अनाश्वास्ये इत्यस्य सोऽपि अर्थः। अतः यत् सत्रम् अस्माभिः आचरितं वर्तते, एतत् सत्रं सामान्यं न, किन्तु विशेषसत्रं वर्तते। अतः अस्मिन् सत्रे यः धूमः समुत्पन्नः, तेन धूमेन वयं धूम्रवर्णयुक्ताः सञ्जाताः। अस्माकं देहाः धूम्रवर्णयुक्ताः केवलं न, तेन देहस्यैव पावित्र्यम् इति न, हरिकथायाः श्रवणेन अस्माकम् अन्तःकरणमपि शुद्धं भवेत् इति दृष्ट्या अयं सूतः अस्माकं श्रीमद्भागवतामृतं पाययति, आपाययति इति उक्तम्। अतः सम्यक् पाययति भवान्, सम्यक् श्रीमद्भागवतकथामृतं भवान् कथयति इत्यर्थः। कर्मण्यस्मिन्ननाश्वास्ये धूमधूम्रात्मनां भवान् आपायेति गोविन्दपादपद्मावं मधु। पादपद्मात् आसवं नाम इत्यस्य अर्थः। पादपद्मात्, भगवतः पादपद्मात् आसूयते इति आसवम्। आसवं किं? मधु। सम्यक् उत्पन्नं भवति। किम् उत्पन्नं भवति? भगवतः कथा श्रूयते किल, भगवतः पादपद्मात् किं सूयते? आसूयते किम्? आसवम्। आसवं किम्? आसूयते। किं समुत्पन्नं? मधु। मधु मधु इति वर्तते किल, मधुररसं मधु। पंचामृते अस्माभिः उपयुज्यते किल मधु, तादृशं मधु समुत्पन्नं वर्तते। अतः तत् पाययति भवान्। तत् न केवलं पाययति, आपाययति। सम्यक् अस्माकं यथा ज्ञानं भवेत्, भगवद्भक्तिः उद्रिक्ता भवेत्, तथा भवान् आपाययति अस्माकं कृते। अतः अस्माभिः भवान् अवश्यम् अस्माभिः भवान् शंसनीयो वर्तते, आशीर्वादयोग्यो वर्तते। अतः वयम् आशीर्वादं भवन्तं प्रति प्रयच्छामः इति उक्तम्। कर्मण्यस्मिन्ननाश्वास्ये धूमधूम्रात्मनां भवान् आपायेति गोविन्दपादपद्मासवं मधु इति तेन उक्तम्। अनेन योऽयं सत्रयागः अस्माभिरारब्धः, सः सत्रयागः सफलतां गतः इत्यर्थः। ज्ञातं वा? हरे नमः। श्रीकृष्णार्पणमस्तु। हरे नमः आचार्य। अत्र किं कः भवति? श्रोतव्यं मया? नैव पद्मावती, अत्र किं भवति? 10 व्याख्यानानि सन्ति। एकैकस्मिन् व्याख्याने एकैकम् अर्थं लिखन्ति ते। अन्यान्य अर्थाः विलिखिताः सन्ति। समीचीनं वर्तते, परन्तु सर्वमपि समीचीनम्। अर्थज्ञानं न सञ्जातं वा? अर्थज्ञानं सञ्जातं, किन्तु कुतः द्वितीयः अर्थः अभवत् अहं सम्यक् न अवगच्छामि, किन्तु सामान्यः अर्थः ज्ञातः। पुनः एकवारं श्रोतव्यम्। आम् आचार्य, निश्चयेन। पुनः नैव तथैव, तदर्थम् आरम्भे एव मङ्गलाचरणं वक्तव्यम् इति उक्तं। पिबत भागवतं रसम् आलयम्। आलयं यावत्पर्यन्तम् अस्माकं गृहे वासः भवति, अर्थात् अस्मिन् देहे जीवः वसति, तावत्पर्यन्तं पुनः पुनः
श्रीमद्भागवतं श्रोतव्यम् पिबत भागवतं रसम् आलयम् देहनाशपर्यन्तं लिंगदेहभंगपर्यन्तं लयपर्यन्तम् आलयम् इत्यस्य अर्थः कः लयपर्यन्तं कस्य लयः लिंगदेहस्य लिंगदेहभंगपर्यन्तं श्रीमद्भागवतकथामृतं वारं वारं श्रोतव्यम् तेन विशेषज्ञानं भवति इति उच्यते अतः मया तु पुनः हरये नमः इति उच्यते हरये नमः। हरे नमः, धन्यवादः। तुलसी महोदय महोदये समीचीनं